सदा विजन्मर्षदिने दवप्रभो निमन्त्रिदन्यादिवधू महीसुरा महानसस्त्वां सविदे निदायसा महानसादौ ववृदे व्रजेश्वरी ददो भवत्राणनियुक्तबालगप्रवीदि सङ्क्रन्दनसङ्गुलारवैः विमिश्रमस्रावि भवत्समीपदः परिष्फुटस्तारुचडश्चडारवः ततस्तदा कर्णन सम्भ्रमप्रमप्रकम्बि वक्षोजपराव्रजाङ्गनाः भवन्दमन्दर्तकृषु समन्ददः विनिष्पदस्तारुणदारुमध्यकम् शिशोरको किं किमभूदिधिसृतं प्रदाव्य नन्दः पशुभाष्यभोक्तुराः भवन्दमालोक्येशोदयाकृतं समाज्वसन्नसृजलार्कलोचनाः कस्को नु कौस्तस्फुत एष विस्मयः विसङ्गडं यच्च कडं विवाडिदं न कारणं किञ्चिदि हे विदेशिदाः स्वनासिकादत्तगरास्वदीचाः कुमारकस्यास्य वयोधरार्तिनः प्ररोदने लोलपदाम्बुजाहदं मया दृष्टमनो विवर्यकाद् इति सदे पालकपालका जगुः प्रिया ददा किञ्चिद जानदामिदं कुमारगाणाम् अधिदुर्कडं वचः भवत्प्रभावा विदुरैरिदीरिदं मनाहि वाचङ्क्यद दृष्टभूदनैः प्रवालताम्रं किमिदं पदं शदं सरोजरम्यौ नुकरौ विरोचितौ इति प्रसर्त करुणातरङ्गिदाः स्वदङ्गमाभस्प्रसूरङ्गनाजनाः अये सुदं देहि जगत्पदे कृपा तरङ्गपादात् परिपादमध्यमे इति स्म सङ्गृह्य पिदा स्वदङ्गकं मुहुर्मुहुः शिष्यति जातकण्डकः अनोनिलीनक्लिहन्तुमागदः सुरारिरेवं भवदा विशिंसितः रजो विनो दृष्टममुष्य दत्तदं ससुत्तसत्त्वे द्वैनीलवान् ध्रुवं प्रभूचिदैस्तत्र ददो द्विजादिभिः विशेषदोलम्बितमङ्गलाशिषः व्रजं निजैर्बाल्यरसैर्विमोहयन् मरुत्पुरादीसरुजां जीहि मे।